कृष्णास्याकरेष्टोऽग्नये त्वा स्वाहा वेदिरसि बर्हिते त्वा स्वाहा बर्हिरसि सृभ्यः त्वा स्वाहा दिवे त्वान्तरिक्षाय त्वा पृथिव्यै त्वा स्वधा पितृभ्योर्भवबर्हिषद्भ्य ऊर्जा पृथिवीम् गच्छत विष्णास्तोपोऽस्योर्णामृतसन्त्वा स्पृणामि स्वासस्थम् देवेभ्यो गन्धर्वोऽसि विश्वावसुर्विश्वस्मादीशतो यजमानस्य परिधिरिडगीडित इन्द्रस्य बाहुरसि दक्षिणो यजमानस्य परिधिरिडगीडितो मित्रावरुणौ त्वोत्तरतः परिधत्ताम् ध्रुवेण धर्मणा यजमानस्य परिधिरिडगीडितः सूर्यस्त्वा पुरस्तात् पादुकस्याश्रितविशस्या वीतिहोत्रन्त्वागवे द्युमन्तकम् समिधीमह्यग्ने बृहन्तमध्वरे विशो यन्त्रस्थो वसूनागम् रुद्राणामादित्यानागम् सदसि सीतजुहोरुपभृध्रुवासि घृताति नाम्ना प्रियेण नाम्ना प्रिये सदसि सीतैता असदन् सुकृतस्य लोके विष्णो पाहि पाहि यज्ञम् पाहि यज्ञपतिम् पाहि मा यज्ञनियम्।